अन्धकारः भवति। यदि वयं शीघ्रं न गच्छामः तर्हि तेलो बेलो नाम अरण्यमार्गमध्ये अत्यन्तं भयानकाः चोराः भवन्ति एव। वयं त्वरया गच्छामः चेत् चोरेभ्यः मुक्तिं प्राप्नुयाम। गत्वा गत्वा मम पादयोः पीडा अस्ति। इदानीं त्वरया चलितुं न शक्यते। कृपया भवन्तः सर्वे अग्रे गच्छन्तु। हे अम्बा, भवती पृष्ठतः एव अस्ति। एतावत् पर्यन्तं तावदेव आगच्छति वा? एतादृशं गच्छति चेत् वयम् अरण्यस्य पारं कदापि गन्तुं न शक्नुमः। किञ्चित् शीघ्रं चलतु। यदि मम कृते सर्वे प्रतीक्षां कुर्वन्ति तर्हि चोराणां वशं गच्छेयुः एव। मम चिन्ता मास्तु। भवन्तः सर्वे अग्रे गच्छन्तु। सर्वे तारकेश्वरं समीपं मेलिष्यामः। समीचीनं समीचीनम्। अहो, चतुर्षु दिक्षु अन्धकारः एव दृश्यते। समीपे कोऽपि न दृश्यते। अहम् अरण्ये एव अस्मि। हे भगवन्, त्वमेव शरणं, त्वमेव मार्गदर्शकः। किञ्चित् ध्वनिं शृणोमि। कश्चन आगच्छति। दीर्घः बलवान् हस्ते काष्ठं धृत्वा मम समीपम् आगच्छति। हे, कात्र अस्ति? हे तात। का त्वं? हे तात, अहं तव पुत्री शारदा अस्मि। अहो एतस्याः मुखं दिव्यतेजसा विकसति। कुलदेवता एव भवति। हे तात, अहं दक्षिणेश्वरं गन्तुं मार्गं न जानामि। मम सहचराः अग्रे गताः। भवतः जामाता कोल्कत्तायां दक्षिणेश्वरे निवसति। भवान् अद्य देवः इव आगतः। कृपया मां तत्र नयतु। मां दृष्ट्वा तव जामाता अतीव प्रसन्नः भविष्यति। हे पुत्री, का त्वं? का भवति? हे मातः, अहं तव पुत्री शारदा। सौभाग्येन त्वं च पिता च मां दृष्टवन्तौ, अन्यथा मम कादशः भविष्यत् इति न जानामि। चिन्ता मास्तु पुत्री, आवां तव मातापितरौ तया सह सम्भाषणम् अत्यन्तं प्रीतिदायकम्। एषा मम परिवारस्य सदस्या एव अस्ति। कुतः आगच्छति? कुत्र गन्तव्यम्? अहं कामार्पुकूरतः आगच्छामि। दक्षिणेश्वरकालीमन्दिरे तव जामाता साधनां करोति। तेषां सेवां कर्तुं तत्र गच्छामि। प्रातः कालात् आरभ्य भ्रमणं कृत्वा श्रान्ता अस्ति। किं वा खादितवती? मातुः अनुग्रहः प्राप्तः। वयं धन्याः। एतावत् पर्यन्तं भवान् अत्र एव अस्ति वा? मातुः कृते किञ्चित् अन्नम् आनयतु। अहम् इदानीमेव अन्नम् आनयामि। माता, उपविशतु। जामाता दक्षिणेश्वरे किं करोति? भवत्याः जामाता लौकिकविषयेषु न आसक्तः। सदा कालीमातुः चरणयोः ध्यानं करोति। अस्तु, जामाता शङ्करः, भवती पार्वती। तत्र पार्श्वे तृणं विस्तार्य तस्य उपरि वस्त्रम् अपि विस्तारयति। सर्वे मिलित्वा खादन्ति। शय्यां सज्जीकरोति। तदनन्तरं द्वे निद्रा कुरुतः। चोरः जागृतः एव रक्षणं करोति।
सञ्जातं सूर्यः उदितः पक्षिणः अपि कूजन्ति। हे उत्तिष्ठ। शारदे उत्तिष्ठ, वयं तारकेश्वरं गमिष्यामः। तारकेश्वरे सहचराः दृश्यन्ते। एते एव मम सहचराः, तैः सह दक्षिणेश्वरं गमिष्यामि। भवन्तः अपि तत्र आगच्छताम्। अस्तु। स्थानं त्यक्तुं न इच्छति वा? शारदा अग्रे गच्छति, पुनः पुनः पृष्ठतः दृष्ट्वा गच्छति। हे अम्बा, भवती आगता? शारदां दृष्ट्वा सर्वे अनुचराः मुदिताः। हे शारदे, एतानि जनकानि मार्गमध्ये खादितुं वस्त्रे बध्नामि। तत्पश्चात् चोरस्य परिवाराः शारदादेव्याः अनन्यभक्ताः अभवत्। एतत् वृत्तान्तं पवित्रतायाः माहात्म्यं, तस्याः जीवनम् अस्माकं प्रेरणादायकं। पवित्रता एव शारदादेवी। अस्मिन् सन्दर्भे चोरः अपि तस्याः पवित्रतायाः प्रभावे सौहार्दं प्रकटितवान् इति खलु विशेषतया ध्यानार्हम्। शारदादेवी सन्निधौ दुर्जनाः अपि सज्जनाः भवन्ति। एवमेव वयं सर्वे पवित्रगुणम् अङ्गीकर्तुं प्रयतामहे। मङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। सृष्टिस्थितिविनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणि नमोऽस्तुते। शरणागतदीनार्थ पवित्राय परायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते। ద్వితీయ దృశ్యం, రెండవ ఘట్టము. అద్భుతమైన గురు శిష్య సంబంధం. తన తీక్షణమైన జిజ్ఞాసతో దేవుణ్ణి చూసావా అని ప్రశ్నించే యువనరేంద్రుడిని శ్రీ రామకృష్ణ పరమహంస తన పవిత్ర స్పర్శతో ఎలా మేల్కొల్పారో మనం చూస్తాం. నరేంద్రుడిలోని సందేహాల చీకటిని తొలగించి ప్రపంచాన్ని ప్రభావితం చేసిన స్వామి వివేకానందగా మార్చిన ఆ పవిత్ర ప్రయాణమే ఈ నాటకానికి మకుటం. శ్రీ రామకృష్ణ పరమహంసः तस्य पवित्रेण मनसा युवनरेन्द्रस्य संशयान् कथं निवारितवान्, कथं च तं विवेकानन्दं संस्कृतवान् इति अत्र वयं द्रक्ष्यामः. एतत् वृत्तान्तम् आध्यात्मिक इतिहासस्य एकम् अद्भुतघटना अस्ति. कथं जिज्ञासोः नरेन्द्रस्य मनः करुणामयस्य गुरोः पादपद्मयोः दासोहम् अभवत्, तदेव अत्र प्रदर्शितम्. प्रथमदृश्यं. स्थानं कोल्कता, दक्षिणेश्वरम् 1881 तमे वर्षे. दक्षिणेश्वरमन्दिरे एकस्मिन् लघुप्रकोष्ठे श्रीरामकृष्णः आसने उपविशति. तस्य मुखे दिव्यं मन्दहासम्. तस्मिन्नेव समये व्याकुलमनसा नरेन्द्रः प्रविशति. महाशय, अहम् एतं प्रश्नं बहून् पण्डितान्, अर्चकान्, नेतॄन् च अपृच्छम्. कोऽपि मह्यं योग्यम् उत्तरं न दत्तवान्. अतः अहं भवन्तं पृच्छामि, किं भवान् ईश्वरं दृष्टवान्? आम्, यथा अहं त्वां पश्यामि तथैव अहम् ईश्वरं पश्यामि, इतोपि अत्यन्तं स्पष्टतया पश्यामि. देवः द्रष्टुं शक्यते, तेन सह सम्भाषणमपि शक्यते. यदि कश्चित् श्रद्धया ईश्वरार्थं रोदिति तर्हि सः निश्चयेन तं पश्यति. प्रथमवारं कश्चित् मनुष्यः स्वानुभवेन वदति यत् सः ईश्वरं दृष्टवान् इति.
अत्र सन्देहास्पदं नास्ति। द्वितीयदृश्यम्। श्रीरामकृष्णः नरेन्द्रं स्पर्शां कर्तुं प्रयत्नं करोति। तिष्ठतु। नरेन्द्रः पृष्ठतः सरति। भवान् मां किं करोति? भवान् मां सम्मोहयितुं प्रयत्नं करोति? मम कुटुम्बः अस्ति, तस्य रक्षणं कर्तव्यं, मम भाविजीवनमपि अस्ति। किमर्थं भयं नरेन्द्र? अहं केवलं स्वर्णं शोधयामि। वत्स, त्वं मूलस्वर्णमसि। मया त्वं जगतः कृते सुन्दराभूषणरूपेण परिवर्तनीयः। अस्तु, सर्वं ससमयं भविष्यति। पञ्चवर्षाणि यावत् तयोः संवादः प्रचलति। नरेन्द्रः गुरोः प्रतिवाक्यं परिशीलयति। सः गुरोः दिव्यदर्शनानि भ्रमः इति चिन्तयति। सः अद्वैतभावम् अङ्गीकर्तुं निराकरोति। किं भवान् कथयति यत् एतत् पात्रमीश्वरः, एषः मार्जारः अपि ईश्वरः? किम् अहमपि ईश्वरः? एतत् सर्वं निरर्धकम्। एषः केवलं भवतः मनसि भ्रमा। प्रतीक्षस्व नरेन्, अचिरादेव त्वम् एतत् सर्वं सत्यम् इति अङ्गीकरिष्यसि। जगदम्बा माम् उक्तवती, त्वं नरः सप्तऋषिमण्डलात् आगतः, त्वं मानवानां दुःखं निवारयितुम् अत्र आगतः। तृतीयदृश्यम्। यदा गुरुः रुग्णः सन् अन्तिमशय्यायां काशीपुरे आसीत्, तदा नरेन्द्रस्य मनसि पुनः सन्देहः उत्पन्नः। किम् एतादृश्यां वेदनायां स्थितः मनुष्यः ईश्वरः भवितुं शक्नोति? यदि सः इदानीं वदेत् तर्हि एव अहं विश्वसिमि इति। नरेन्द्रस्य मौनं विचारं ज्ञात्वा गुरुः मन्दस्वरेण वदति, यः रामः कृष्णः च आसीत्, सः एव इदानीम् अस्मिन् शरीरे रामकृष्णः अस्ति। अस्मिन् शुद्धनिशब्दे नरेन्द्रः अहङ्कारः विनष्टः। सः स्वस्य सर्वशक्तिं दत्तवान्, येन सः मानवालिं शिक्षयेत्। सर्वे संशयाः गताः। वेदान्तसिंहः अन्ततः जागृतः अभवत्। In the history of humanity, there arise beings who cannot be measured by ordinary standards. They do not come merely to teach, they come to awaken. Such was Sri Ramakrishna. To some, a simple priest, to others, a God intoxicated saint. But in truth, he was an experience, a living harmony of all paths to the divine. चतुर्थदृश्यम्। नरेन्द्रः इदानीं स्वामी विवेकानन्दः इति सुप्रसिद्धः। सः श्रोतॄन् प्रति पश्यति।
गुरोः शक्तिः इदानीं जगतः शक्तिः अस्मि आत्मानं दुर्बलं मा मन्यत्वं डु नाट् काल् योर् सेल्स् वीक् यूयं सर्वे अमृतस्य पुत्राः यू आर् द चिल्ड्रन् आफ् इम्मार्टल् ब्लिस्. It was this very love and message of his master Sri Ramakrishna that Swamiji carried across the oceans. At the World Parliament of Religions in Chicago, when he addressed the gathering as Sisters and Brothers of America, it wasn't just a speech. It was the roar of his soul conquered the heart of the world. It was a roar of a soul that had realized God. In that moment, his purity and love conquered the heart of the world. Yet, Swamiji remained humble disciple. When asked to write a biography of his master, he wept and said, "Words are too small for that infinite life." Unable to bind the infinite with words, Swamiji chose music as his offering. From the depths of surrender rose the hymn, Khandana Bhava Bandhana. Each evening as it is sung in prayer, Aratrikam, it becomes bridge from the restless heart of humanity to the boundless compassion revealed through Sri Ramakrishna. Today these children showed us that purity is the ultimate power. It transformed a dacoit into a devotee and a skeptic into a world teacher. It is the eternal light that connects our past, our language, and our future. The love, purity, and grace of Sri Ramakrishna flow like a perennial river into every heart that calls on him sincerely. So let us open our hearts to that living stream and cast the mold of our lives into the mold of our lives into the mold of his life, that we too may awaken this love, purity, and light. Shunvantu Vishve शृण्वन्तु विश्वे अमृतस्य पुत्राः आये धामानि दिव्यानि तस्मुः वेदावेदं पुरुषं महान्तम् आदिर्वर्णं तमसः परस्तात् तमेव विदित्वा अतिमृत्युमेति नान्यः पन्थान् विद्यते उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत. Arise, awake, and not stop not till the goal is reached. उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत. Let us say together, arise, Arise, awake, awake, and stop not till the goal is reached. उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत. arise, awake, and stop not till the goal is reached. मम नाम सान्विका. अहं सप्तमकक्षायां पठामि. अस्मिन् नाटके अहं लक्ष्मी अस्मि. मम नाम नित्यसन्तोषिनी. अहं सप्तमकक्षायां पठामि. अस्मिन् नाटके शिवरामः अस्मि. मम नाम कमम्पाटी साहिती प्रज्ञा. अहं नवमकक्षायां पठामि. अस्मिन् नाटके अहं कथावाचिका अस्मि. मम नाम हविषा. अहं
षष्ठकक्षायां पठामि। अस्मिन् नाटके चोरः अस्मि। मम नाम जयश्री। अहं षष्ठमकक्षायां पठामि। अस्मिन् नाटके अहं चोरस्य पत्नी अस्मि। मम नाम संहिता। अहं दशमकक्षायां पठामि। अस्मिन् नाटके अहं शारदा अस्मि। मम नाम तन्मयः। अहं नवमकक्षायां पठामि। अस्मिन् नाटके विवेकानन्दः अस्मि। मम नाम चन्द्रशेखरः। अहम् अष्टमकक्षायां पठामि। अस्मिन् नाटके अहं श्रीरामकृष्णः अस्मि। वयं विवेकानन्द बालविकासकेन्द्रस्य छात्राः स्मः। तत्र योगाध्ययनं, मूर्तित्रयस्य प्रेरणादायककथाः, वैदिकश्लोकाः, भजनानि अपि प्रतिरविवासरे पठामः। अस्मभ्यं संस्कृतं बहु रोचते। जयतु संस्कृतं, वदतु संस्कृतं, जयतु संस्कृतं, वदतु संस्कृतं। धन्यवादाः। जयतु श्रीरामकृष्णः, जयतु श्रीराम। जयतु श्रीरामकृष्ण, जयतु श्री शारदा माता, जय स्वामी विवेकानंद। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। जय रामकृष्ण।